ଆଜ୍ଞା ଜୟ ଜଗନ୍ନାଥ ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ବୋଲ ହରି ହରି ବୋଲ ହରି ହରି ବୋଲ परिवेशिता विजयते गोपाल चोडामणि ओम श्री परमात्मने नमः अथो पञ्चदशोऽध्यायः भगवान उवाच उर्ध्वमूल बधस्ताखमस्वधं प्राहुरप्रयम् छन्दांश्चेयस्य वर्णानि यस्तन्वेद स वेद वेत् ग्रन्थेर्विमुक्ता सुखदोखसङ्गै गच्छन्ति मूढान्वयम् तदर्थङ्कोणपावकः जलगतवाण निवर्तन्ते तत्तामम् परमस्वाद्वात्मतीश्वरः गृहेतकम् तेजो जगद भासयते अखिलम् यच्छन्नावति यश्चाग्नो तत्ते यच्यते हरि बोलो हरि हरि बोलो हरि हरि बोलो यो लोकत्रयमाविश्चर्वत्नाभयनीश्वर यस्मात् करमतेतोः मकृत्वमयानघ एतदवद्यावद्यमाञ्च कृतकृत्यश्च भारत ॐ शस्व ब्रह्मविद्यायाम् योगशास्त्रे सप्तमयोग नाम पञ्चदशोऽध्यायः हरेः ॐ मास्ते कार्यो आरिष्टाणे मे स्वस्तेण बृहरदो अन्ते देवा जनरायश्च कराय रसन्तः पुत्राः शिवे देवा अदितर्पञ्चजना